रसायन सिद्धि प्रयोग, पावर ऑफ एल्केमी। शिवः शक्तिः कामः क्षितिरथ रविशीतकिरणः स्मरो हंसः शक्रस्तदनुच परामारहरयः अमीहृल्लेखाभिस्त्रिशिभिरवसानेषु घटिताः भवन् भजन्ते वर्णास्ते तव जननि नामावयवता। विनियोगः अस्य श्री त्रिपुरसुन्दरी महाविद्या शताक्षरी बीजमन्त्राणां शिवशक्तिः कामः इति द्वात्रिंशन्मन्त्रस्य ईशानभैरवऋषिः गायत्र्यनुष्टुप् छन्दसि श्री महात्रिपुरसुन्दरी देवता शिं बीजं ह्रीं शक्तिः ओम आं ह्रीं कीलकं मम सर्वकामना पूर्त्यर्थे जपे विनियोगः। ह्रां अंगुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां स्वाहा। ह्रूं मध्यमाभ्यां वषट्। ह्रैं अनामिकाभ्यां हुं। ह्रौं कनिष्ठिकाभ्यां बहुषट्। ह्रः करतलकरपृष्ठाभ्यां भट्। ह्रां हृदयाय नमः। ह्रीं शिरसे स्वाहा। ह्रूं शिखाय वषट्। ह्रैं कवचाय हुं। ह्रौं नेत्रत्रयाय बहुषट्। ह्रः अस्त्राय फट्। ईशानभैरवऋषे नमः शिरसि गायत्र्यनुष्टुप् छन्दोभ्यां नमः मुखे श्री महात्रिपुरसुन्दरी देवताय नमः हृदि शिं बीजाय नमः लिंगे ह्रीं शक्तये नमः नाभौ ओम आं ह्रीं कीलकाय नमः पादयोः मम सर्वकामना पूर्त्यर्थे जपे विनियोगाय नमः। अञ्जलौ सर्वांगे ध्यानम् चतुर्भुजां चकोराक्षीं चारुचन्दनचर्चितां शुक्लवर्णां त्रिनयनां वरदां च शुचिस्मितां रत्नालङ्कारभूषाढ्यां श्वेतमाल्योपशोभितां देववृन्दैरभिवन्द्यां सेवितां मोक्षकाङ्क्षिभिः शकारं परमेशानि शृणुवर्णं शुचिस्मिते रक्तवर्णप्रभाकारं स्वयं परमकुण्डली चतुर्वर्गप्रदं देवि शकारं ब्रह्मविग्रहं पञ्चदेवमयं वर्णं पञ्चप्राणात्मकं प्रिये रत्नपञ्चतमोद्युक्तं त्रिकूटसहितं सदा त्रिशक्तिसहितं वर्णं आत्मादितत्त्वसंयुतं इकारं परमानन्दं सुगन्धं कुङ्कुमच्छवि हरिब्रह्ममयं वर्णं सदाशिवमयं प्रिये महाशक्तिमयं देवि गुरुब्रह्ममयं तथा विश्वत्रयमयं वर्णं परब्रह्मसमन्वितं ऊर्ध्वाधः कृज्जिता मध्ये रेखा तत्संगता भवेत् लक्ष्मीर्वाणी तथेन्द्राणि क्रमात् तास्वेव संवशेत् धूम्रवर्णां महारौद्रीं पीताम्बरयुताम्बरां कामदां सिद्धिदां सौम्यां नित्योत्साहविवर्धिनीं चतुर्भुजां च वरदां हरिचन्दनभूषिताम्। पञ्चोपचारैः सम्पूज्य लं पृथ्वीतत्त्वात्मिकायै ललितादेव्यै गन्धं परिकल्पयामि। हं आकाशतत्त्वात्मिकायै ललितादेव्यै पुष्पं परिकल्पयामि। यं वायुतत्त्वात्मिकायै ललितादेव्यै धूपं परिकल्पयामि। रं वह्नितत्त्वात्मिकायै ललितादेव्यै दीपं परिकल्पयामि। बं जलतत्त्वात्मिकायै ललितादेव्यै नैवेद्यं परिकल्पयामि। सं सर्वतत्त्वात्मिकायै ललितादेव्यै सर्वोपचारान् परिकल्पयामि। ॐ शिं
नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः ॐ शिं नमः।